चंडिकाय ओम नमः चंडिकाय ओम अस्य श्री उत्तर चरित्रस्य रुद्ररुषि महासरस्वती देवता अनुष्टुप छंदः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रजपे विनियोगः उत्तरचरित्रजपे विनियोगः ध्यानम् ओं घंटा शूलहला निशंख मुसले चक्रं धनु सायक हस्ताब्जैर्दधतिं घनंत बिलस सीतांशुतुल्य प्रभा गौरी देह समुद्भवं त्रिजगतां आधार पूर्वं महा पूर्वं अत्र सरस्वती मनुभजे शुंभादि दैत्यारदिनी ओं क्लीं ऋषिर्वाच पुरा शुंभ निशुंभाभ्यं असुराभ्यं सचीपते त्रैलोक्यं यज्ञभागाश्च हृतामदबलाश्रया तावेव सूर्यतं तद्वदधिकारं तथैन्दवं कौबेरमथ जाम्यं च चक्रात् वरुणस्य च तावेव पवनर्धिं च चक्रतूर्वर्णिकर्म च ततो देवा विनिर्धूता भ्रष्टराज्या पराजिताः हृताधिकारास्त्रिदशास्तभ्यं सर्वे निराकृताः महासुराभ्यं तं देवीं संस्मरन्त्य पराजिताम् तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलः भवतं नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरम् जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवा उचुः नमो देव्यै महादेव्यै शिवायै सततं नमः प्रकृते भद्रायै यतः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चन्द्ररूपिणी सुखायै सततं नमः कल्याण्यै प्रणतां बुद्धि सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्मी सर्वाण्यै ते नमो नमः सर्वाण्यै ते नमो नमः सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिणी ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः धूम्रायै सततं अति सौम्याति रौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः देव्यै कृत्यै नमो नमः देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति सद्दिता नमास्तस्यै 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 नमो नमः नमास्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमास्तस्यै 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 नमो नमः नमास्तस्यै
तस्यै नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमः
तस्सी नमो नमः नमः तस्सी नमो नमः। इंद्रियाणाम अधिष्ठात्री भूतानं चाखिलेषु भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चीतिरूपेण जाकृत्स्नम् एतद् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्ट संशया तथा सुरेन्द्रेण दिनेषु सुरै पूर्वमभीष्ट संशया तथा सुरेन्द्रेण दिनेषु सेवि करोतु सान शुभहेतुरीश्वरी करोतु सान शुभहेतुरीश्वरी शुभानि भद्रा न्यभिहन्तु चापद शुभानि भद्रा न्यभिहन्तु चापद। जासाम्प्रतं चोद्धत दैत्यतापितै रश्माभिरीशा च सुरैर्नमस्यति। जा च स्मृता तत् क्षणमेव हन्ति न सर्वापदो भक्ति विनम्रमूर्तिः सर्वापदो भक्ति विनम्रमूर्तिः। ओम ऋषिर्वाच एवं स्तवादियुक्तानं देवानं तत्र पार्वती स्नातुमभ्याजौ तो ये जन्नव्या नृपनन्दना। साब्रवित्तान् सुरान् शुभ्रु अर्भवद्भिस्तुयतेऽत्र का शरीरकोशतस्याः समुद्भूता ब्रवीत् शिवा। स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतै देवैः समेतैः समरे निशुम्भेन पराजितै। शरीरकोशाज्जतस्य पार्वत्या निःसृतम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णाभुत्सापि पार्वती कालिकेति समाख्याता हिमाचल कृताश्रया। ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यै शुम्भनिशुम्भयो भृत्यौ शुम्भनिशुम्भयोः। ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः भृत्यौ शुम्भनिशुम्भयोः। ॐ नमः चण्डिकायै। दुर्गतिनाशिनि दुर्गे जय जय दुर्गतिनाशिनि दुर्गे जय जय कालविनाशिनि काली जय जय कालविनाशिनि काली जय जय रमा उमा ब्रह्माणी जय जय राधा सीता रुक्मिणी जय जय राधा सीता रुक्मिणी जय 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 दुर्गा जय मातारा जय जय दुर्गा जय मातारा जय गणेश जय शुभागारा जय गणेश जय शुभागारा जय गणेश जय शुभागारा।